श्री एकमुखी हनुमान कवचम्। ईश्वर उवाच। एकदा सुखमासीनं शङ्करं लोकशङ्करं प्रप्रक्ष गिरिजाकान्तं कर्पूरधवलं शिवम्। पार्वत्युवाचः। भगवन् देवदेवेश लोकनाथ जगत्प्रभो शोकाकुलानां लोकानां केन रक्षा भवेद्भवम्। संग्रामे संकटे घोरे भूतप्रेतादिके भये दुःखदावाग्निसन्तप्त चेतसां दुःखभागिनां। महादेव उवाच। शृणु देवी प्रवक्ष्यामि लोकानां हितकाम्यया विभीषणाय रामेण प्रेम्णां दत्तं च यत्पुरा। कवच कपिनाथस्य वायुपुत्रस्य धीमतः गुह्यं तत्ते प्रवक्ष्यामि विशेषाक्षणुसुन्दरी। विनियोगः। ॐ अस्य श्रीहनुमानकवचे स्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीवीरो हनुमान् परमात्मा देवता अनुष्टुप्छन्दः मारुतात्मज इति बीजम् अञ्जनीसूनिरिति शक्तिः लक्ष्मणप्राणदाता इति जीवः श्रीरामभक्तिरिति कवचं लङ्काप्रदाहक इति कीलकम्। मम सकलकार्यसिद्ध्यर्थे जपे विनियोगः। ॐ ध्यानं ध्यायेद्बालदिवाकरं द्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखप्रशस्तयशसं देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतम् उद्यन्मार्तण्डकोटिप्रकटरुचियुतं चारुवीरासनस्थं मौजीं यज्ञोपवीताभरणरुचिशिखा शोभितं कुण्डलाढ्यं भक्तानामिष्टदं न प्रणतमनुजदं वेदनादप्रमोदं ध्यायेद्देवं विधेयप्रवगकुलपतिं गोष्पदीभूतवर्धिं वज्राङ्गपिङ्गकेशाढ्यं स्वर्णकुण्डलमण्डितम् उद्यद्यक्षणं दोर्दण्डं हनुमन्तं विचिन्तये। स्फटिकाभं स्वर्णकान्तिं द्विभुजं चाकृताञ्जलिं कुण्डलद्वयसंशोभिमुखान् भोजं हरिं भजे। ॐ नमो हनुमते हनुमदाख्य रुद्राय सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु। ॐ ह्रां ह्रीं ह्रूं ठं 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 फट् स्वाहा। ॐ नमो हनुमते शोभिताननाय यशोऽलङ्कृताय अञ्जनीगर्भसम्भूताय रामलक्ष्मणनन्दकाय कपिसैन्यप्रकाशय पर्वतोत्पाटनाय सुग्रीवसाह्यकरणाय परोच्चाटनाय कुमारब्रह्मचर्याय गम्भीरशब्दोदयाय। ॐ ह्रां ह्रीं ह्रूं सर्वदुष्टग्रहनिवारणाय स्वाहा। ॐ नमो हनुमते सर्वग्राहं भूत भविष्यद्वर्तमान दूरस्थ समीपस्थान क्षिन्धि क्षिन्धि भिन्दि भिन्दि सर्वकालदुष्ट बुद्धिमुच्चाटयोच्चाटयो परबलान् क्षोभय क्षोभय मम सर्वकार्याणि साधय साधय। ॐ ह्रां ह्रीं ह्रूं फट् देहि ॐ शिवसिद्धिः ॐ ह्रां ह्रीं ह्रूं स्वाहा। ॐ नमो हनुमते परकृतयन्त्रमन्त्र परहङ्कार भूतप्रेतपिशाच परदृष्टि सर्वतर्जन चेटकविद्या सर्वग्रहभयं निवारय निवारय बध बध पच पच दल दल विलय विलय सर्वाणि कुयन्त्राणि कुट्टय कुट्टय ह्रां ह्रीं ह्रूं फट् स्वाहा। ॐ नमो हनुमते पाहि पाहि एहि एहि सर्वग्रहभूतानां शाकनी डाकनीनां। विषमदुष्टानां सर्वेषामाकर्षय कर्षय मर्दय मर्दय क्षेदय क्षेदय मृत्युन्मारय मारय शोषय शोषय प्रज्वल प्रज्वल भूतमण्डल पिशाचमण्डल निरसनाय भूतज्वर प्रेतज्वर चातुर्थिकज्वर विष्णुज्वर महेशज्वर छिन्दि छिन्दि भिन्दि भिन्दि अक्षशूल पक्षशूल शिरोभ्यन्तर शूल गुल्मशूल पित्तशूल ब्रह्मराक्षस पिशाचगुलक्षेदनं कुरु प्रबल नागकुल विषं निर्विषं कुरु कुरु झटति झटति। ॐ ह्रां ह्रीं ह्रूं फट् सर्वग्रह निवारणाय स्वाहा। ॐ नमो हनुमते पवनपुत्राय वैश्वानर पापदृष्टि चोरदृष्टि हनुमदाज्ञास्फुर ॐ स्वाहा। ॐ ह्रां ह्रीं ह्रूं फट् घे घे स्वाहा। श्रीराम उवाच। हनुमान् पूर्वतः पातु दक्षिणे पवनात्मजः पातु प्रतीच्यां रक्षोघ्नः पातु सागरपारगः उदीच्यामूर्ध्वगः पातु केसरी प्रियनन्दनः अधस्ताद्विष्णुः भक्तस्तु पातु मध्यं च पावनिः अवान्तरः दिशः पातु सीताशोकविनाशकः लङ्काविदाहकः पातु सर्वापद्भ्यो निरन्तरं सुग्रीवसचिवः पातु मस्तकं वायुनन्दनः भालं पातु महावीरो भ्रुवोर्मध्ये निरन्तरं नेत्रेक्षायापहारी च पातु नः प्लवगेश्वरः कपोले कर्णमूले च पातु श्रीरामकिङ्करः नाशाग्रमञ्जनीसूनु पातु वक्त्रं हरीश्वरः वाचं रुद्रप्रिये पातु जिह्वा पिङ्गललोचनः पातु दन्तान् फाल्गुनेष्टाश्चिबुकं दैत्यपादः पातु कण्ठं च दैत्यारिः स्कन्धौ पातु सुरार्चितः भुजौ पातु महातेजाः करौ तो चरणायुधः नखान्नखायुधः पातु कुक्षिं पातु कपीश्वरः वक्षो मुद्रापहारी च पातु पार्श्वे भुजायुधः लङ्काविभञ्जनः पातु पृष्ठदेशे निरन्तरं नाभिं च रामदूतस्तु कटिं पात्वनिलात्मजः गुह्यं पातु महाप्राज्ञो लिङ्गपातु शिवप्रियः ऊरू च जानुनी पातु लङ्काप्रासादभञ्जनः जङ्घे पातु कपिश्रेष्ठो गुल्फौ पातु महाबलः अचलोद्धारकः पातु पादौ भास्करसन्निभः अङ्गान्यमितसत्त्वाढ्यः पातु पादाङ्गुलिस्तथा सर्वाङ्गानि महाशूरः पातु रामाणि चात्मवान्। हनुमत्कवच यद्यस्तु पठेद्विद्वान् विचक्षणः स एव पुरुषश्रेष्ठो भुक्तिं मुक्तिं च विन्दति। त्रिकालमेककालं वा पठेन्मासत्रयं सदा सर्वानरिपुक्षणा जित्वा स पुमान्न श्रियमाप्नुयात्। मध्यरात्रे जलं स्थित्वा सप्तवारं पठेद्यदि क्षयापस्मारकुष्ठादि तापज्वरनिवारणम्। अश्वत्थमूलेऽर्कवारे स्थित्वा पठति यः पुमान् अचलां श्रियमाप्नोति सङ्ग्रामे विजयं तथा। लिखित्वा पूजयेद्यस्तु सर्वत्र विजयी भवेत्। यः करेद्धारयेन्नित्यं स पुमान् श्रियमाप्नुयात्। विवादे द्यूतकाले च द्यूते राजकुले रणे दशवारं पठेद्रात्रौ मिताहारो जितेन्द्रियः। विजयं लभते लोके मानुषेषु नराधिपः। भूतप्रेतमहादुर्गे रणे सागरसम्प्लवे सिंहव्याघ्रभये चोग्रे सरशस्त्रास्त्रपातने शृङ्खलाबन्धने चैव कारागृहनियन्त्रणे कैयास्तोभे वह्निचक्रे क्षेत्रे घोरे सुदारणे शोके महारणे चैव बालग्रहविनाशनं। सर्वदा तु पठेन्नित्यं जयमाप्नुत्य संशयं। भूर्जे च वसने रक्ते क्षीमे च तालपत्रके त्रिगन्धे नाथमस्यैव विलिख्य धारयेन्नरः। 5 7 त्रिलोहैर्वा गोपितकवचं शुभं। गले कट्यां बहुमूले कण्ठे शिरसि धारितं। सर्वान् कामानवाप्नुयात् सत्यं श्रीरामभाषितं। श्री एकमुखी हनुमत् कवचं श्री हनुमत् अर्पणमस्तु। श्री एकमुखी हनुमान कवचम्। ईश्वर उवाच। एकदा सुखमासीनं शङ्करं लोकशङ्करं प्रप्रक्ष गिरिजाकान्तं कर्पूरधवलं शिवम्। पार्वत्युवाचः। भगवन् देवदेवेश लोकनाथ जगत्प्रभो शोकाकुलानां लोकानां केन रक्षा भवेद्भवम्। संग्रामे संकटे घोरे भूतप्रेतादिके भये दुःखदावाग्निसन्तप्त चेतसां दुःखभागिनां। महादेव उवाच। शृणु देवी प्रवक्ष्यामि लोकानां हितकाम्यया। विभीषणाय रामेण प्रेम्णां दत्तं च यत्पुरा। कवच कपिनाथस्य वायुपुत्रस्य धीमतः गुह्यं तत्ते प्रवक्ष्यामि विशेषाक्षणुसुन्दरी। विनियोगः। ॐ अस्य श्री हनुमानकवचे स्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीवीरो हनुमान् परमात्मा देवता अनुष्टुप् छन्दः मारुतात्मज इति बीजम् अञ्जनीसूनिरिति शक्तिः लक्ष्मणप्राणदाता इति जीवः। श्रीरामभक्तिरिति कवचं लङ्काप्रदाहक इति कीलकम्। मम सकलकार्यसिद्ध्यर्थे जपे विनियोगः। ॐ ध्यानं ध्यायेद्बालदिवाकरं द्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखप्रशस्तयशसं देदीप्यमानं रुचा। सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतम्। उद्यन्मार्तण्डकोटिप्रकटरुचियुतं चारुवीरासनस्थं मौजीं यज्ञोपवीताभरणरुचिशिखा शोभितं कुण्डलाढ्यं भक्तानामिष्टदं न प्रणतमनुजदं वेदनादप्रमोदं ध्यायेद्देवं विधेयप्रवगकुलपतिं गोष्पदीभूतवर्धिं। वज्राङ्गपिङ्गकेशाढ्यं स्वर्णकुण्डलमण्डितम् उद्यद्यक्षणं दोर्दण्डं हनुमन्तं विचिन्तये। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखान् भोजं हरिं भजे। ॐ नमो हनुमते हनुमदाख्य रुद्राय सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु। ॐ ह्रां ह्रीं ह्रूं ठं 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 फट् स्वाहा। ॐ नमो हनुमते शोभिताननाय यशोऽलङ्कृताय अञ्जनीगर्भसम्भूताय रामलक्ष्मणनन्दकाय कपिसैन्यप्रकाशय पर्वतोत्पाटनाय सुग्रीवसाह्यकरणाय परोच्चाटनाय कुमारब्रह्मचर्याय गम्भीरशब्दोदयाय। ॐ ह्रां ह्रीं ह्रूं सर्वदुष्टग्रहनिवारणाय स्वाहा। ॐ नमो हनुमते सर्वग्राहं भूत भविष्यद्वर्तमान दूरस्थ समीपस्थान क्षिन्धि क्षिन्धि भिन्दि भिन्दि सर्वकालदुष्ट बुद्धिमुच्चाटयोच्चाटयो परबलान् क्षोभय क्षोभय मम सर्वकार्याणि साधय साधय। ॐ ह्रां ह्रीं ह्रूं फट् देहि ॐ शिवसिद्धिः ॐ ह्रां ह्रीं ह्रूं स्वाहा। ॐ नमो हनुमते परकृतयन्त्रमन्त्र परहङ्कार भूतप्रेतपिशाच परदृष्टि सर्वतर्जन चेटकविद्या सर्वग्रहभयं निवारय निवारय बध बध पच पच दल दल विलय विलय सर्वाणि कुयन्त्राणि कुट्टय कुट्टय ह्रां ह्रीं ह्रूं फट् स्वाहा। ॐ नमो हनुमते पाहि पाहि एहि एहि सर्वग्रहभूतानां शाकिनी डाकिनीनां विषमदुष्टानां सर्वेषामाकर्षय कर्षय मर्दय मर्दय क्षेदय क्षेदय मृत्युन्मारय मारय शोषय शोषय प्रज्वल प्रज्वल भूतमण्डल पिशाचमण्डल निरसनाय भूतज्वर प्रेतज्वर चातुर्थिकज्वर विष्णुज्वर महेशज्वर छिन्दि छिन्दि भिन्दि भिन्दि अक्षशूल पक्षशूल शिरोभ्यन्तर शूल गुल्मशूल पित्तशूल ब्रह्मराक्षस पिशाचगुलक्षेदनं कुरु प्रबल नागकुल विषं निर्विषं कुरु कुरु झटति झटति। ॐ ह्रां ह्रीं ह्रूं फट् सर्वग्रहनिवारणाय स्वाहा। ॐ नमो हनुमते पवनपुत्राय वैश्वानर पापदृष्टि चोरदृष्टि हनुमदाज्ञास्फुर ॐ स्वाहा। ॐ ह्रां ह्रीं ह्रूं फट् घे घे स्वाहा। श्रीराम उवाच। हनुमान् पूर्वतः पातु दक्षिणे पवनात्मजः पातु प्रतीच्यां रक्षोघ्नः पातु सागरपारगः उदीच्यामूर्ध्वगः पातु केसरी प्रियनन्दनः अधस्ताद्विष्णुः भक्तस्तु पातु मध्यं च पावनिः अवान्तरः दिशः पातु सीताशोकविनाशकः लङ्काविदाहकः पातु सर्वापद्भ्यो निरन्तरं सुग्रीवसचिवः पातु मस्तकं वायुनन्दनः भालं पातु महावीरो भ्रुवोर्मध्ये निरन्तरं नेत्रेक्षायापहारी च पातु नः प्लवगेश्वरः कपोले कर्णमूले च पातु श्रीरामकिङ्करः नाशाग्रमञ्जनीसूनु पातु वक्त्रं हरीश्वरः वाचं रुद्रप्रिये पातु जिह्वा पिङ्गललोचनः पातु दन्तान् फाल्गुनेष्टाश्चिबुकं दैत्यपादः पातु कण्ठं च दैत्यारिः स्कन्धौ पातु सुरार्चितः भुजौ पातु महातेजाः करौ तो चरणायुधः नखान्नखायुधः पातु कुक्षिं पातु कपीश्वरः वक्षो मुद्रापहारी च पातु पार्श्वे भुजायुधः लङ्काविभञ्जनः पातु पृष्ठदेशे निरन्तरं नाभिं च रामदूतस्तु कटिं पात्वनिलात्मजः गुह्यं पातु महाप्राज्ञो लिङ्गपातु शिवप्रियः ऊरू च जानुनी पातु लङ्काप्रासादभञ्जनः जङ्घे पातु कपिश्रेष्ठो गुल्फौ पातु महाबलः अचलोद्धारकः पातु पादौ भास्करसन्निभः अङ्गान्यमितसत्त्वाढ्यः पातु पादाङ्गुलिस्तथा सर्वाङ्गानि महाशूरः पातु रामाणि चात्मवान्। हनुमत्कवच यद्यस्तु पठेद्विद्वान् विचक्षणः स एव पुरुषश्रेष्ठो भुक्तिं मुक्तिं च विन्दति। त्रिकालमेककालं वा पठेन्मासत्रयं सदा सर्वानरिपुक्षणा जित्वा स पुमान्न श्रियमाप्नुयात्। मध्यरात्रे जलं स्थित्वा सप्तवारं पठेद्यदि क्षयापस्मारकुष्ठादि तापज्वरनिवारणम्। अश्वत्थमूलेऽर्कवारे स्थित्वा पठति यः पुमान् अचलां श्रियमाप्नोति सङ्ग्रामे विजयं तथा। लिखित्वा पूजयेद्यस्तु सर्वत्र विजयी भवेत्। यः करेद्धारयेन्नित्यं स पुमान् श्रियमाप्नुयात्। विवादे द्यूतकाले च द्यूते राजकुले रणे दशवारं पठेद्रात्रौ मिताहारो जितेन्द्रियः। विजयं लभते लोके मानुषेषु नराधिपः। भूतप्रेतमहादुर्गे रणे सागरसम्प्लवे सिंहव्याघ्रभये चोग्रे शरशस्त्रास्त्रपातने शृङ्खलाबन्धने चैव कारागृहनियन्त्रणे कय्यास्तोभे वह्निचक्रे क्षेत्रे घोरे सुदारणे शोके महारणे चैव बालग्रहविनाशनं सर्वदा तु पठेन्नित्यं जयमाप्नुत्य संशयं। भूर्जे च वसने रक्ते क्षीमे चाप्तालपत्रके त्रिगन्धे नाथमस्यैव विलिख्य धारयेन्नरः। 5 7 त्रिलोहैर्वा गोपितकवचं शुभं गले कट्यां बहुमूले कण्ठे शिरसि धारितं सर्वान् कामानवाप्नुयात् सत्यं श्रीरामभाषितं। श्री एकमुखी हनुमत् कवचं श्री हनुमत् अर्पणमस्तु। श्री एकमुखी हनुमान कवचम्। ईश्वर उवाच। एकदा सुखमासीनं शङ्करं लोकशङ्करं प्रप्रक्ष गिरिजाकान्तं कर्पूरधवलं शिवम्। पार्वत्युवाचः। भगवन् देवदेवेश लोकनाथ जगत्प्रभो शोकाकुलानां लोकानां केन रक्षा भवेद्भवम्। संग्रामे संकटे घोरे भूतप्रेतादिके भये दुःखदावाग्निसन्तप्त चेतसां दुःखभागिनां। महादेव उवाच। शृणु देवी प्रवक्ष्यामि लोकानां हितकाम्यया विभीषणाय रामेण प्रेम्णां दत्तं च यत्पुरा। कवच कपिनाथस्य वायुपुत्रस्य धीमतः गुह्यं तत्ते प्रवक्ष्यामि विशेषाक्षणुसुन्दरी। विनियोगः। ॐ अस्य श्रीहनुमानकवचे स्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीवीरो हनुमान् परमात्मा देवता अनुष्टुप्छन्दः मारुतात्मज इति बीजम् अञ्जनीसूनिरिति शक्तिः लक्ष्मणप्राणदाता इति जीवः श्रीरामभक्तिरिति कवचं लङ्काप्रदाहक इति कीलकं। मम सकलकार्यसिद्ध्यर्थे जपे विनियोगः। ॐ ध्यानं ध्यायेद्बालदिवाकरं द्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखप्रशस्तयशसं देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतम् उद्यन्मार्तण्डकोटिप्रकटरुचियुतं चारुवीरासनस्थं मौजीं यज्ञोपवीताभरणरुचिशिखा शोभितं कुण्डलाढ्यं भक्तानामिष्टदं न प्रणतमनुजदं वेदनादप्रमोदं ध्यायेद्देवं विधेयप्रवगकुलपतिं गोष्पदीभूतवर्धिं वज्राङ्गपिङ्गकेशाढ्यं स्वर्णकुण्डलमण्डितम् उद्यद्यक्षणं दोर्दण्डं हनुमन्तं विचिन्तये। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखान् भोजं हरिं भजे। ॐ नमो हनुमते हनुमदाख्य रुद्राय सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु। ॐ ह्रां ह्रीं ह्रूं ठं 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 फट् स्वाहा। ॐ नमो हनुमते शोभिताननाय यशोऽलङ्कृताय अञ्जनीगर्भसम्भूताय रामलक्ष्मणनन्दकाय कपिसैन्यप्रकाशय। पर्वतोत्पाटनाय सुग्रीवसाह्यकरणाय परोच्चाटनाय कुमारब्रह्मचर्याय गम्भीरशब्दोदयाय ॐ ह्रां ह्रीं ह्रूं सर्वदुष्टग्रहनिवारणाय स्वाहा। ॐ नमो हनुमते सर्वग्राहं भूत भविष्यद्वर्तमान दूरस्थ समीपस्थान क्षिन्धि क्षिन्धि भिन्दि भिन्दि सर्वकालदुष्ट बुद्धिमुच्चाटयोच्चाटयो परबलान् क्षोभय क्षोभय मम सर्वकार्याणि साधय साधय। ॐ ह्रां ह्रीं ह्रूं फट् देहि ॐ शिवसिद्धिः ॐ ह्रां ह्रीं ह्रूं स्वाहा। ॐ नमो हनुमते परकृतयन्त्रमन्त्र परहङ्कार भूतप्रेतपिशाच परदृष्टि सर्वतर्जन चेटकविद्या सर्वग्रहभयं निवारय निवारय बध बध पच पच दल दल विलय विलय सर्वाणि कुयन्त्राणि कुट्टय कुट्टय ह्रां ह्रीं ह्रूं फट् स्वाहा। ॐ नमो हनुमते पाहि पाहि एहि एहि सर्वग्रहभूतानां शाकिनी डाकिनीनां विषमदुष्टानां सर्वेषामाकर्षय कर्षय मर्दय मर्दय क्षेदय क्षेदय मृत्युन्मारय मारय शोषय शोषय प्रज्वल प्रज्वल भूतमण्डल पिशाचमण्डल निरसनाय भूतज्वर प्रेतज्वर चातुर्थिकज्वर विष्णुज्वर महेशज्वर छिन्दि छिन्दि भिन्दि भिन्दि अक्षशूल पक्षशूल शिरोभ्यन्तर शूल गुल्मशूल पित्तशूल ब्रह्मराक्षस पिशाचगुलक्षेदनं कुरु प्रबल नागकुल विषं निर्विषं कुरु कुरु झटति झटति। ॐ ह्रां ह्रीं ह्रूं फट् सर्वग्रहनिवारणाय स्वाहा। ॐ नमो हनुमते पवनपुत्राय वैश्वानर पापदृष्टि चोरदृष्टि हनुमदाज्ञास्फुर ॐ स्वाहा। ॐ ह्रां ह्रीं ह्रूं फट् घे घे स्वाहा। श्रीराम उवाच। हनुमान् पूर्वतः पातु दक्षिणे पवनात्मजः पातु प्रतीच्यां रक्षोघ्नः पातु सागरपारगः उदीच्यामूर्ध्वगः पातु केसरी प्रियनन्दनः अधस्ताद्विष्णुः भक्तस्तु पातु मध्यं च पावनिः अवान्तरः दिशः पातु सीताशोकविनाशकः लङ्काविदाहकः पातु सर्वापद्भ्यो निरन्तरं सुग्रीवसचिवः पातु मस्तकं वायुनन्दनः भालं पातु महावीरो भ्रुवोर्मध्ये निरन्तरं नेत्रेक्षायापहारी च पातु नः प्लवगेश्वरः कपोले कर्णमूले च पातु श्रीरामकिङ्करः नाशाग्रमञ्जनीसूनु पातु वक्त्रं हरीश्वरः वाचं रुद्रप्रिये पातु जिह्वा पिङ्गललोचनः पातु दन्तान् फाल्गुनेष्टाश्चिबुकं दैत्यपादः पातु कण्ठं च दैत्यारिः स्कन्धौ पातु सुरार्चितः भुजौ पातु महातेजाः करौ तो चरणायुधः नखान्नखायुधः पातु कुक्षिं पातु कपीश्वरः वक्षो मुद्रापहारी च पातु पार्श्वे भुजायुधः लङ्काविभञ्जनः पातु पृष्ठदेशे निरन्तरं नाभिं च रामदूतस्तु कटिं पात्वनिलात्मजः गुह्यं पातु महाप्राज्ञो लिङ्गपातु शिवप्रियः ऊरू च जानुनी पातु लङ्काप्रासादभञ्जनः जङ्घे पातु कपिश्रेष्ठो गुल्फौ पातु महाबलः अचलोद्धारकः पातु पादौ भास्करसन्निभः अङ्गान्यमितसत्त्वाढ्यः पातु पादाङ्गुलिस्तथा सर्वाङ्गानि महाशूरः पातु रामाणि चात्मवान्। हनुमत्कवच यद्यस्तु पठेद् विद्वान् विचक्षणः स एव पुरुषश्रेष्ठो। भुक्तिं मुक्तिं च विन्दति। त्रिकालमेककालं वा पठेन्मासत्रयं सदा। सर्वानरिपुक्षणा जित्वा सा पुमान्न श्रियमाप्नुयात्। मध्यरात्रे जलं स्थित्वा सप्तवारं पठेद्यदि। क्षयापस्मारकुष्ठादि तापज्वरनिवारणम्। अश्वत्थमूलेऽर्कवारे स्थित्वा पठति यः पुमान्। अचलां श्रियमाप्नोति संग्रामे विजयं तथा। लिखित्वा पूजयेद्यस्तु सर्वत्र विजयी भवेत्। यः करेद्धारयेन्नित्यं स पुमान् श्रियमाप्नुयात्। विवादे द्यूतकाले च द्यूते राजकुले रणे। दशवारं पठेद्रात्रौ मिताहारो जितेन्द्रियः। विजयं लभते लोके मानुषेषु नराधिपः। भूतप्रेतमहादुर्गे रणे सागरसम्प्लवे। सिंहव्याघ्रभये चोग्रे शरशस्त्रास्त्रपातने। शृङ्खलाबन्धने चैव कारागृहनियन्त्रणे। कय्यास्तोभे वह्निचक्रे क्षेत्रे घोरे सुदारणे। शोके महारणे चैव बालग्रहविनाशनं। सर्वदा तु पठेन्नित्यं जयमाप्नुत्यसंशयं। भूर्जे च वसने रक्ते क्षीमे चाप्तालपत्रके। त्रिगन्धे नाथमस्यैव विलिख्य धारयेन्नरः। 5 7 त्रिलोहैर्वा गोपितकवचं शुभं। गले कट्यां बहुमूले कण्ठे शिरसि धारितं। सर्वान् कामानवाप्नुयात् सत्यं श्रीरामभाषितं। श्री एकमुखी हनुमत् कवचं श्री हनुमत् अर्पणमस्तु। श्री एकमुखी हनुमान कवचम्। ईश्वर उवाच। एकदा सुखमासीनं शङ्करं लोकशङ्करं। प्रप्रक्ष गिरिजाकान्तं कर्पूरधवलं शिवम्। पार्वत्युवाचः। भगवन् देवदेवेश लोकनाथ जगत्प्रभो। शोकाकुलानां लोकानां केन रक्षा भवेद्भवम्। संग्रामे संकटे घोरे भूतप्रेतादिके भये। दुःखदावाग्निसन्तप्त चेतसां दुःखभागिनां। महादेव उवाच। शृणु देवी प्रवक्ष्यामि लोकानां हितकाम्यया। विभीषणाय रामेण प्रेम्णां दत्तं च यत्पुरा। कवच कपिनाथस्य वायुपुत्रस्य धीमतः। गुह्यं तत्ते प्रवक्ष्यामि विशेषाक्षणुसुन्दरी। विनियोगः। ॐ अस्य श्री हनुमानकवच स्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः श्रीवीरो हनुमान् परमात्मा देवता। अनुष्टुप् छन्दः। मारुतात्मज इति बीजम्। अञ्जनीसूनिरिति शक्तिः। लक्ष्मणप्राणदाता इति जीवः। श्रीरामभक्तिरिति कवचं। लङ्काप्रदाहक इति कीलकम्। मम सकलकार्यसिद्ध्यर्थे जपे विनियोगः। ॐ ध्यानं ध्यायेद्बालदिवाकरं द्युतिनिभं देवारिदर्पापहं। देवेन्द्रप्रमुखप्रशस्तयशसं देदीप्यमानं रुचा। सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं। संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतम्। उद्यन्मार्तण्डकोटिप्रकटरुचियुतं चारुवीरासनस्थं। मौजीं यज्ञोपवीताभरणरुचिशिखा शोभितं कुण्डलाढ्यं। भक्तानामिष्टदं न प्रणतमनुजदं वेदनादप्रमोदं। ध्यायेद्देवं विधेयप्रवगकुलपतिं गोष्पदीभूतवर्धिं। वज्राङ्गपिङ्गकेशाढ्यं स्वर्णकुण्डलमण्डितम्। उद्यद्यक्षणं दोर्दण्डं हनुमन्तं विचिन्तये। स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखान् भोजं हरिं भजे। ॐ नमो हनुमते हनुमदाख्यरुद्राय सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु। ॐ ह्रां ह्रीं ह्रूं ठं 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 फट् स्वाहा। ॐ नमो हनुमते शोभिताननाय यशोऽलङ्कृताय अञ्जनीगर्भसम्भूताय रामलक्ष्मणनन्दकाय कपिसैन्यप्रकाशय पर्वतोत्पाटनाय सुग्रीवसाह्यकरणाय परोच्चाटनाय कुमारब्रह्मचर्याय गम्भीरशब्दोदयाय। ॐ ह्रां ह्रीं ह्रूं सर्वदुष्टग्रहनिवारणाय स्वाहा। ॐ नमो हनुमते सर्वग्राहं भूत भविष्यद्वर्तमान दूरस्थ समीपस्थान छिन्धि छिन्धि भिन्दि भिन्दि सर्वकालदुष्ट बुद्धिमुच्चाटयोच्चाटयो परबलान् क्षोभय क्षोभय मम सर्वकार्याणि साधय साधय। ॐ ह्रां ह्रीं ह्रूं फट् देहि ॐ शिवसिद्धिः ॐ ह्रां ह्रीं ह्रूं स्वाहा। ॐ नमो हनुमते परकृतयन्त्रमन्त्र परहङ्कार भूतप्रेतपिशाच परदृष्टि सर्वतर्जन चेटकविद्या सर्वग्रहभयं निवारय निवारय बध बध पच पच दल दल विलय विलय सर्वाणि कुयन्त्राणि कुट्टय कुट्टय ह्रां ह्रीं ह्रूं फट् स्वाहा। ॐ नमो हनुमते पाहि पाहि एहि एहि सर्वग्रहभूतानां शाकिनी डाकिनीनां विषमदुष्टानां सर्वेषामाकर्षय कर्षय मर्दय मर्दय क्षेदय क्षेदय मृत्युन्मारय मारय शोषय शोषय प्रज्वल प्रज्वल भूतमण्डल पिशाचमण्डल निरसनाय भूतज्वर प्रेतज्वर चातुर्थिकज्वर विष्णुज्वर महेशज्वर छिन्दि छिन्दि भिन्दि भिन्दि अक्षशूल पक्षशूल शिरोभ्यन्तर शूल गुल्मशूल पित्तशूल ब्रह्मराक्षस पिशाचगुलक्षेदनं कुरु प्रबल नागकुल विषं निर्विषं कुरु कुरु झटति झटति। ॐ ह्रां ह्रीं ह्रूं फट् सर्वग्रहनिवारणाय स्वाहा। ॐ नमो हनुमते पवनपुत्राय वैश्वानर पापदृष्टि चोरदृष्टि हनुमदाज्ञास्फुर ॐ स्वाहा। ॐ ह्रां ह्रीं ह्रूं फट् घे घे स्वाहा। श्रीराम उवाच। हनुमान् पूर्वतः पातु दक्षिणे पवनात्मजः पातु प्रतीच्यां रक्षोघ्नः पातु सागरपारगः उदीच्यामूर्ध्वगः पातु केसरी प्रियनन्दनः अधस्ताद्विष्णुः भक्तस्तु पातु मध्यं च पावनिः अवान्तरः दिशः पातु सीताशोकविनाशकः लङ्काविदाहकः पातु सर्वापद्भ्यो निरन्तरं सुग्रीवसचिवः पातु मस्तकं वायुनन्दनः भालं पातु महावीरो भ्रुवोर्मध्ये निरन्तरं नेत्रेक्षायापहारी च पातु नः प्लवगेश्वरः कपोले कर्णमूले च पातु श्रीरामकिङ्करः नाशाग्रमञ्जनीसूनु पातु वक्त्रं हरीश्वरः वाचं रुद्रप्रिये पातु जिह्वा पिङ्गललोचनः पातु दन्तान् फाल्गुनेष्टाश्चिबुकं दैत्यपादः पातु कण्ठं च दैत्यारिः स्कन्धौ पातु सुरार्चितः भुजौ पातु महातेजाः करौ तो चरणायुधः नखान्नखायुधः पातु कुक्षिं पातु कपीश्वरः वक्षो मुद्रापहारी च पातु पार्श्वे भुजायुधः लङ्काविभञ्जनः पातु पृष्ठदेशे निरन्तरं नाभिं च रामदूतस्तु। कटिं पात्वनिलात्मजः। गुह्यं पातु महाप्राज्ञो लिङ्गं पातु शिवप्रियः। ऊरू च जानुनी पातु लङ्काप्रासादभञ्जनः। जङ्घे पातु कपिश्रेष्ठो गुल्फौ पातु महाबलः। अचलोद्धारकः पातु पादौ भास्करसन्निभः। अङ्गान्यमितसत्त्वाढ्यः पातु पादाङ्गुलिस्तथा। सर्वाङ्गानि महाशूरः पातु रामाणि चात्मवान्। हनुमत्कवच यद्यस्तु पठेद्विद्वान् विचक्षणः। स एव पुरुषश्रेष्ठो भुक्तिं मुक्तिं च विन्दति। त्रिकालमेककालं वा पठेन्मासत्रयं सदा। सर्वानरिपुक्षणा जित्वा स पुमान्न श्रियमाप्नुयात्। मध्यरात्रे जलं स्थित्वा सप्तवारं पठेद्यदि। क्षयापस्मारकुष्ठादि तापज्वरनिवारणम्। अश्वत्थमूलेऽर्कवारे स्थित्वा पठति यः पुमान्। अचलां श्रियमाप्नोति सङ्ग्रामे विजयं तथा। लिखित्वा पूजयेद्यस्तु सर्वत्र विजयी भवेत्। यः करे धारयेन्नित्यं स पुमान् श्रियमाप्नुयात्। विवादे द्यूतकाले च द्यूते राजकुले रणे। दशवारं पठेद्रात्रौ मिताहारो जितेन्द्रियः। विजयं लभते लोके मानुषेषु नराधिपः। भूतप्रेतमहादुर्गे रणे सागरसम्प्लवे। सिंहव्याघ्रभये चोग्रे शरशस्त्रास्त्रपातने। शृङ्खलाबन्धने चैव कारागृहनियन्त्रणे। कय्यास्तोभे वह्निचक्रे क्षेत्रे घोरे सुदारणे। शोके महारणे चैव बालग्रहविनाशनं। सर्वदा तु पठेन्नित्यं जयमाप्नुत्य संशयं। भूर्जे च वसने रक्ते क्षीमे चाप्तालपत्रके। त्रिगन्धे नाथमस्यैव विलिख्य धारयेन्नरः। पञ्चसप्तत्रिलोहैर्वा गोपितकवचं शुभं। गले कट्यां बहुमूले कण्ठे शिरसि धारितं। सर्वान् कामानवाप्नुयात् सत्यं श्रीरामभाषितं। श्री एकमुखी हनुमत्कवचं श्री हनुमत् अर्पणमस्तु।